ಶ್ರುತಿಸ್ಮೃತಿ ಪುರಾಣಾನಾಂ ಆಲಯಂ ಕರುಣಾಲಯಂ ನಮಾಮಿ ಭಗವತ್ಪಾದ ಶಂಕರಂ ಲೋಕಶಂಕರಂ. ಅಪಾರ ಕರುಣಾ ಸಿಂಧುಂ ಜ್ಞಾನದಂ ಶಾಂತರೂಪಿಣಂ ಶ್ರೀಚಂದ್ರಶೇಖರ ಗುರುಂ ಪ್ರಣಮಾಮಿ ಮುದಾನ್ವಹಂ. जगत्यनुष्टुप अनुष्टुप पञ्चा अनुस्तु विद्यानो स्तुप पञ्चा सह सहेति सह बृहत्युष्णिः उष्णिः ककुप ककुप् सूचिभिः सूचिभिः शम्यन्तु शम्यन्तु त्वा त्वेदित्वा द्विपदायाः द्विपदा इति द्विपदाः याश्चतुष्पदाः चतुष्पदास्त्रिपदाः चतुःपदा इति चतुः पदाः त्रिपदायाः त्रिपदा इति त्रिपदाः याश्च षट्पदाः षट्पदा इति षट्पदाः विच्छन्दायाः विच्छन्दा इति विच्छन्दाः याश्च सच्छन्दाः सच्छन्दाः सूचिभिः सच्छन्दा इति सच्छन्दाः सूचिभिः शम्यन्तु शम्यन्तु त्वा त्वेदित्वा महानाम्यो रेवत्याः महानाम्य इति महानाम्यः रेवत्यो विश्वाः विश्वा आशाः आशाः प्रभुवारीः प्रभुवारीरिति प्रभुवारीः मैधिर्विद्युताः विद्युतो वाचाः विद्युत इति विद्युताः वाचः सूचिभिः सूचिभिः शम्यन्तु शम्यन्तु त्वा त्वेदित्वा नार्यस्ते ते पत्न्याः पत्न्यो लोमवि विचिन्वन्तो चिन्वन्तो मनीषया मनीषयेति मनीषया देवानाम् पत्न्याः पत्न्यो दिशाः दिशः सूचिभिः सूचिभिः शम्यन्तु शम्यन्तु त्वा वेदित्वा रजता हरे
युज्यन्ते कर्माभिः कर्माभिरिति कर्माभिः अश्वस्य वाजिनः वाजिनस्त्वचि त्वचि सिमाः सिमाः शम्यन्तो शम्यन्तु शम्यन्ति शम्यन्ति